हरिः नारायणपरम् ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ध्याता ध्यानन्नारायणः परः यच्च किञ्चिज्जगत्सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलन्तपति तत्र ऋचस्तदृचा मण्डलकम् स ऋचाल्लोकोऽथ ज एष एतस्मिन्मण्डले चिर्दीप्यते तानि सामानि स साम्नाल्लोकोऽथ ज एष एतस्मिन्मण्डले चिषि पुरुषस्तानि जजोगुंषि स यजुषा मण्डलगुं स यजुषाल्लोकः सैषा त्रय्येव विद्यातपतिज एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेज ओजो बलं यशश्चक्षुश्रोत्रमात्मा मनो मन्युर्मनुर्मृत्युः सत्यो मित्रो भाजुराकाशः प्राणो लोकपालः कः किङ्कन्तत्सत्यमन्नममृतो जीवो विश्वः कथमस्वजम्भुः ब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिर्ब्रह्मणः सायुज्यगुं स लोकतामाप्नोत्येतासामेव देवतानागुं सायुज्यगुं सार्ष्टितागुं समानलोकतामाप्नोति ज एवं वेदेत्युपनिषत् हरिः